नमस्ते मित्राणि सर्वे कथं सन्ति सम्यक् सन्ति इति चिन्तयामि। सर्वे पृच्छन्तः आसन् भवान् सम्यक्तया संस्कृतं भाषणं करोति अतः अस्माकं कृते अपि संस्कृतं पाठयतु इति। इदानीं तस्य परिहारः लब्धः। इतः परं जनवरी 14 तः 14 दिनाङ्कतः अस्माभिः संस्कृतमणि संस्कृत आन्लैन् क्लासेस् इति आरम्भं कुर्मः। तत्र सर्वे गत्वा पञ्चीकरणं कुर्वन्तु। तत्र रिजिस्ट्रेशन् लिङ्क् मया स्थापितमस्ति मम स्टोरी मध्ये, प्रतिदिनं स्थापयामि च। तत्र गत्वा शीघ्रातिशीघ्रं कुर्वन्तु। तत्र एज् रिस्ट्रिक्शन् अस्ति वा इति पृष्टवन्तः, नास्ति, सर्वेषां कृते अस्ति। केवलं नित्यप्रार्थनाश्लोकाः इति यत्र वर्तते तत्र केवलं बालानां कृते अस्ति, तत् केवलम्। अन्यत्र सर्वत्रापि सर्वेषां कृते वयोमितिः नास्ति, सर्वे आगन्तुं शक्नुवन्ति। आगत्य संस्कृतं पठन्तु। सर्वे गत्वा शीघ्रातिशीघ्रं पञ्चीकरणं कुर्वन्तु। पञ्चीकरणं नाम रिजिस्ट्रेशन् कुर्वन्तु। इदानीम् एतावत्पर्यन्तं बहवः कृतवन्तः, अतः इदानीमेव 10 दिनेषु एव आरभ्यते कक्षाः। अतः शीघ्रातिशीघ्रं यदि भवन्तः पञ्चीकरणं कुर्वन्ति तर्हि भवद्भिः अपि संस्कृतं भाषयितुं शक्नुवन्ति। पुनः मिलामि आन्लैन् कक्षायां। तावता राम राम।